यस्यां हिरण्यं विन्ध्येयं गामस्त्वं पुरुषाणाम् अश्वपूर्वामृतमध्यमस्तिनादप्रबोधनीं श्रियं देवीमुपहये श्रीर्मादेयं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां भगवतीमें शरणमां प्रवर्त्य लक्ष्मीर्मेधसतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि प्रदानदन्तमायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवखक कीर्तिश्रवणासः प्रादुर्भूतोऽस्मिराश्रयस्मिन् कीर्तिमृद्धिं ददातु मे मृत्युपाधामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतमसमृद्धिं च सर्वान् ददातु मे गृहात् गन्धद्वारां द्वादशामिच्छपुष्टां ग्रहीणीं ईश्वरीं सर्वभूतानां तामेयोपये श्रियं श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो मनसक्काममाकोतिं वाचस्